స్టార్ట్. అందరికి జై గురుదత్త. నా పేరు యశిక. నేను 4th క్లాస్ లో చదువుతున్నాను. మా అమ్మ పేరు అరుణ, మా నాన్న పేరు రవికుమార్. నేను ఇవాళ 5th చాప్టర్ భగవద్గీత శ్లోకాలు చెప్పబోతున్నాను. మీ మ్యామ్ పేరు కూడా చెప్పు. మా మ్యామ్ పేరు ఎస్ లక్ష్మి మేడం. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ పంచమోऽధ్యాయः. కర్మ సన్యాస యోగः. అర్జున ఉవాచ సన్యాసం కర్మణా కృష్ణ పునర్యోగం చ సంశసి యచ్ఛ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. శ్రీభగవాన్ ఉవాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. येन सन्नित्य सन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ते न पण्डिताः. एकमप्यास्थितः सम्यक् उभयो विन्दते फलम्. तत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति. सन्यासस्तु महाबाहो दुःखमातुमयो गतः. योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः. सर्वभूतात्मा कुर्वन्नपि न लिप्यते. नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्. पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्. ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा. कायेन मनसा बुद्ध्या केवलैरेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये. युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्. अयुक्तः कामकारेण फले सक्तो निबध्यते. सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी. नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्. न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः. न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते. न तत्ते कस्यचित् पापं न चैव सुकृतं विभुः. अज्ञानेनावृतं ज्ञानं तेन मोह्यन्ति जन्तवः. ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं. तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः यच्छन्ति पुनरावृत्तिम्. ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि शुनि स्वपाके च पण्डिताः समदर्शिनः. इहैव तेऽर्थितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म. तस्मात् ब्रह्मणि ते स्थिताः. न प्रहृष्येत् प्रियं प्राप्य न द्विजेत् प्राप्य च प्रियं. स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. ब्रह्मणि स्थितः. बाह्यस्पर्शेष्व सक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा. योगो भवत्सि दुःखः. మళ్ళీ बाह्यस्पर्शेष्व सक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा. सुखभक्षणमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोने एव ते आदन्तवन्तः कौन्तेय न तेषु रमते बुधः. शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात्. कामक्रोधोद्भवं वेगं निरुक्तः स सुखी नरः. योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम्
వర్తతే విదితాత్మనాం మళ్ళీ చెప్పు. योऽन्तः सुकोऽन्तरा रामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं सर्वभूतहिते रतः బ్రహ్మభూతోధిగచ్చతి. ब्रह्मभूत యోంత సుఖోంత మళ్ళీ చెప్పు. योऽन्तः सुकोऽन्तरा रामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शं कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतीन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। జై గురుదత్త యశిక, చాలా బాగా చెప్పావు. ఈ 21 ఒకటే కొంచెం ప్రాక్టీస్, అదొక్క శ్లోకమే, ఎందుకంటే కన్ఫ్యూజ్ ఉంది. ఈ 24th కూడా బ్రహ్మం యోగి సయోగి బ్రహ్మ నిర్వాణం అనేది చాలా చోట్ల వస్తుంది కదా, కన్ఫ్యూజ్ అవుతుంది. పర్వాలే, కానీ అన్ని బాగా చెప్పావు. వెరీ గుడ్. జై గురుదత్త. ప్రొనౌన్సియేషన్ ఈజ్ వెరీ గుడ్. Thank you. ఓకే.